శ్రీ గురుభ్యో నమః. శ్రీ శంకర భగవత్ విరచిత సౌందర్య లహరి పారాయణము 41 నుంచి మొదలు. తవాదారే మూలే సహసమయయా లాస్య పరయా నవాత్మానాం మన్యే నవరసమహాతాండవనటం उभाभ्यामेताभ्याम् उभयविधिमुद्दिश्य दयया सनाताभ्याजग्ने जनकजननीमज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छाया चूरणशबलं चन्द्रशकलं धनुं शौनासीरं किमिति न बदत्तानि दिशनां दुनोतु द्वान्तं नः दुलितदलितेन्द्रीवरवदं घनस्निग्लाशक्लं चिकुरिनिकुरम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धं सुमनसो वसन्त्यस्मिन् मन्ये बलमतनवाटी विटपिनां तनोतु क्षेमं नः तव वदन सौन्दर्यलहरे परिवाहा स्त्रोता सरणिरवसीमन्तसरणे वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरा द्विषाम्बन्धैर्बन्दी कृतमिव नवीनार्ककिरणम् अरेले स्नाभावा अलिकलभसश्रीभिरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहचरिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माध्यन्ति स्मरदहनचक्ष्णुर्मधुलिहा. ధన్యవాదములు.